श्रीगुरुभ्यो नमः। वागीशाद्या मनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। प्रथमाध्यायस्य चतुर्थे पादे चतुर्दशाधिकरणम् अधुना निरूपणीयं वर्तते। ततः प्राक् पूर्वस्मिन् अधिकरणे ये श्लोकाः उक्ताः तेषाम् अर्थः इतोपि निरूपणीयः अस्ति। तदुच्यते यजमानः परस्तरोऽत्र गुणो वा नाम वा स्तुतिः। यजमानः परस्तरः इत्यस्मिन् वाक्ये गुणः विधीयते वा अथवा परस्परं नामधेयं वा अथवा स्तुतिः इति त्रयः पक्षाः वर्तन्ते इति संशयः प्रदर्शितः। तत्र प्रथमः पूर्वपक्षः उच्यते सामानाधिकरण्येन स्यात् एकस्य अन्यनामता। परस्परं यजमानशब्दः प्रस्तरस्य नामधेयम् अथवा प्रस्तरशब्दः यजमानस्य नामधेयं कुतः तदानीमेव सामानाधिकरण्यं लभ्यते। समानविभक्तिकत्वं समानार्थबोधकत्वं समानविषयप्रतिपादकत्वं लभ्यते इत्यर्थः। किमिव उद्भिदा यजेत इति वत् इति निरूपितम्। तथा च प्रथमः पूर्वपक्षः अनेन श्लोकांशेन उक्तः सामानाधिकरण्येन स्यात् एकस्य अन्यनामता इति। अनन्तरं द्वितीयः पूर्वपक्षः उच्यते गुणो वा यजमानोऽस्तु कार्ये प्रस्तरलक्षिते। गुणः अत्र विधीयते। गुणः इत्युक्ते किम् उद्देशेन किं विधीयते इत्युक्ते प्रस्तरपदेन प्रस्तरकार्यं लक्ष्यते। तथा च लक्षिते प्रस्तरकार्ये प्रस्तरलक्षिते कार्ये अर्थात् प्रस्तरशब्देन लक्षिते प्रस्तरीये कार्ये प्रस्तरेण कर्तव्ये कार्ये यजमानः विधीयते। गुणः कर्ता विधीयते। अत्र अंशांशित्वाद्यभावेन पूर्ववन्नात्र संस्तुतिः। एवं द्वितीयः पूर्वपक्षः उक्तः पूर्वाधिकरणे स्तुतिः निरूपिता तद्वत् अत्र वक्तुं न शक्यते। कुतः अंशांशि भावः अत्र नैव संभवति। पूर्वाधिकरण निरूपित स्तुतिवत् अत्र न संभवति। तदेव अत्र अनुद्यते अंशांशित्वाद्यभावेन पूर्ववत् न अत्र संस्तुतिः। एतावता द्वितीयः पूर्वपक्षः निरूपितः। इतः परं सिद्धान्तः। सिद्धान्ते आदौ प्रथमपूर्वपक्षस्य खण्डनम् अर्थभेदात् अनामत्वम्। अत्यन्तम् अर्थभेदः वर्तते। यजमानः इति पदं प्रस्तरस्य नामधेयं भवितुं नैव अर्हति। अतः भेदः उभयोः स्पष्टं ज्ञातः। अतः नामत्वं न युज्यते। अर्थभेदात् अनामत्वम्। तर्हि गुणविधानम् अङ्गीक्रियते वा? तदपि न। कुतः? गुणश्चेत् प्रह्रियेत सः यजमानः। यदि यजमानः गुणः अत्र विधीयेत प्रस्तरकार्ये तर्हि तस्य दाहः स्यात्। कुतः? प्रस्तरस्य अग्नौ प्रक्षेपः विहितः। तस्मात् गुणश्चेत् सः यजमानः प्रह्रियेत। तर्हि अत्र किम् उच्यते? स्तुतिः यागसाधकताद्वारा यागसाधनत्वेन इत्यर्थः। विधेयप्रस्तरस्य स्तुतिः। विधेयः यः प्रस्तरः तस्य स्तुतिः क्रियते इति सिद्धान्तः। समग्रोऽपि अधिकरणविषयः त्रिषु श्लोकेषु संगृहीतः वर्तते। इतः परम् अग्रे द्रष्टव्यम् अधिकरणं चतुर्दशं जात्यधिकरणम्। अत्रापि स्तुतिः क्रियते इति निरूप्यते कस्मिंश्चित् वाक्ये। तर्हि पूर्वाधिकरणेन अस्य
का संगतिः इत्युक्ते दृष्टान्तसंगतिः एव। अत्रापि पूर्वपक्षः कीदृशः भवति इत्युक्ते गुणः नामधेयं वा उच्यते पूर्वपक्षिणा, परन्तु अत्र विशिष्य पूर्वपक्षस्य निर्देशः न क्रियते, साक्षात् सिद्धान्तः एव वर्तते। कुतः इत्युक्ते अत्र पूर्वपक्षः कोऽपि नूतनः नास्ति। पूर्वस्मिन् अधिकरणे यथा वा नामधेयत्वम् उक्तं स एव पक्षः अथवा गुणविधानपक्षः, उभयोर्मध्ये अन्यतरपक्षः गृहीतः इति कृत्वा तत्र पृथक् पूर्वपक्षस्य निर्देशः न क्रियते। अत्र किं वाक्यं, कः विचारः इति पश्यामः। आग्नेयो ब्राह्मणोऽत्रापि पूर्ववत् सर्वनिर्णयः द्वारं तु मुखजन्यत्वम् आग्नेयत्वेन संस्तवे। इदम् आम्नायते आग्नेयो वै ब्राह्मणः इति एकं वाक्यं गृहीतं, विषयवाक्यं। किं वाक्यमस्ति? आग्नेयो वै ब्राह्मणः इति वाक्यं वर्तते। अत्र अत्यन्त प्रसिद्धार्थ आग्नेय शब्दः न ब्राह्मणस्य नामधेयम्। अत्र नामधेय पक्षः न भवति। कुतः इत्युक्ते ब्राह्मणस्य आग्नेयश्च अत्यन्तं भेदः लोके एव सिद्धः वर्तते। अत्र अत्यंत प्रसिद्धार्थ भेदात् आग्नेय शब्दः न ब्राह्मणस्य नामधेयम्। तर्हि पूर्वस्मिन् अधिकरणे यः प्रथमः पूर्वपक्षः उक्तः सः अत्र भवितुं नार्हति इति ज्ञातम्। तर्हि गुणविधानमस्तु अग्निरूप गुणः विधीयते इति वा अथवा ब्राह्मणः कश्चन कर्तृत्वेन विधीयते इति वा अस्तु। तदानीं पूर्वस्मिन् अधिकरणे यः द्वितीयः पूर्वपक्षः उक्तः सः भवितुमर्हति किल इति चेत् तदानीम् उच्यते नापि अग्निदेवतारूपः गुणः विधीयते। कुतः? अत्र पदं कीदृशमस्ति? आग्नेयः इति पदमस्ति, अर्थात् प्रत्ययान्तं पदं वर्तते। तद्धितप्रत्ययः अस्मिन् पदे वर्तते इत्यभिप्रायः। तर्हि सः तद्धितप्रत्ययः कीदृश अर्थे उपयुज्यते? स्मृत्या व्याकरणशास्त्रेण कस्मिन् अर्थे अयं प्रत्ययः विहितः इत्युक्ते सूक्तहविषोः इति सूत्रं वर्तते। तथा च देवता संबंधी यत् सूक्तं तस्मिन् अर्थे आग्नेयः इत्युक्ते अग्निदेवता संबद्धं सूक्तम् इत्यर्थः, अथवा अग्निदेवता संबद्धं किञ्चित् द्रव्यम् इत्यर्थः। तर्हि सूक्ते हविषि वा एतादृश प्रत्ययः व्याकरणशास्त्रेण विहितः वर्तते। अत्र तु यदि आग्नेय शब्देन कश्चन गुणः उच्यते तदानीं एतादृश विषये तादृश प्रत्ययविधानं नास्ति इति कृत्वा न युज्येत इति उच्यते। पश्यन्तु, नापि अग्निदेवतारूपः गुणः विधीयते। यदि आग्नेय शब्देन अग्निः देवता विधीयते अत्र इत्युच्येत तर्हि शास्त्रं तदनुकूलं नास्ति। अस्माभिरपि यदाग्नेयवाक्ये आग्नेय शब्देन देवता प्राप्तिः उच्यते, परन्तु साक्षात् देवता विधिः इति न अङ्गीक्रियते। अग्निसम्बद्धं द्रव्यम् इत्येव अर्थः स्वीक्रियते आग्नेय शब्दस्य। तत्र अग्निसम्बन्धः अस्ति इति कृत्वा अग्निः अस्मिन् कर्मणि देवता इत्यपि ज्ञायते। साक्षात् तत्पदम् अग्निदेवतामेव बोधयति इति नार्थः। आग्नेय शब्दस्य पुरोडाशः इत्येव अर्थः, अग्निसम्बन्धि द्रव्यमेव अर्थः। अयम् अर्थः गृहीतः वा? गृहीतः। कुतः तथा उच्यते? सूक्तहविषोः इति सूत्रवशात्। तदेव अत्र उच्यते नापि अग्निदेवतारूपः गुणः विधीयते, आग्नेयं सूक्तम् आग्नेयं हविः इत्येवं देवता तद्धितस्य सूक्त हविर्विषयत्वात्। तथा च आग्नेय शब्देन
अत्र अग्निदेवतारूपगुणः विधीयते इति वक्तुं न शक्यते। तर्हि ब्राह्मणशब्देन कश्चन ब्राह्मणः अत्र ऋत्विग्रूपेण विधीयते इत्यस्तु इति चेत् न हि ब्राह्मणः सूक्तं नापि हविः इत्युक्ते आग्नेयः ब्राह्मणः अग्निसम्बन्धि ब्राह्मणः विधीयते इत्यस्तु इति चेत् आग्नेयसम्बन्धः कः अस्ति ब्राह्मणे, सः सूक्तं वा ब्राह्मणः, तदानीम् आग्नेय इति पदप्रयोगः भवितुमर्हति। कदाचित् हविः वा तथापि न सम्भवति। तथा च ब्राह्मणस्य सूक्तत्वाभावात् हविष्ट्वाभावाच्च आग्नेय इति पदप्रयोगः तत्र वक्तुं न शक्यते। कीदृशरूपेण, सूक्तरूपेण वा हविरूपेण वा विधानं न सम्भवति इत्यभिप्रायः। न हि ब्राह्मणः सूक्तं नापि हविः, अतः सम्बन्धवाचि तद्धितान्त आग्नेयशब्देन ब्राह्मणः स्तूयते, अयमेव सिद्धान्तः वर्तते। पश्यन्तु, आग्नेयशब्देन ब्राह्मणः कथं स्तूयते इति चेत् यद्यपि ब्राह्मणे न अग्निसम्बन्धः साक्षादस्ति, साक्षात् अग्निसम्बन्धः नास्ति, तथापि अग्निसम्बन्धः मुखजन्यत्वगुणः ब्राह्मणे विद्यते। पश्यन्तु, अत्र अधिकरणस्य संज्ञा का अस्ति? जात्यधिकरणम् इति वर्तते। जातिः इत्युक्ते प्रभवः, उत्पत्तिः इत्यर्थः। पूर्वाधिकरणे अपि कस्यचित् शब्दस्य स्तुतिपरत्वमेव निरूपितम्, अस्मिन्नपि अधिकरणे तथैव निरूप्यते चेत् किं वैलक्षण्यं वर्तते? किमर्थम् अधिकरणद्वयम् इति प्रश्नः भवति किल? किञ्चित् नूतनम् अधिकरणम् आरभ्यते चेत् पूर्वनिरूपित अधिकरणेषु अयं विषयः न विचारितः स्यात्, अन्यथा अस्मिन् अधिकरणे पुनः निरूपणेन किमपि प्रयोजनं न भवेत्। किञ्चित् तत्र वैशिष्ट्यं प्रतिपादनीयं, तदानीमेव पूर्व अधिकरणापेक्षया अत्र नूतनत्वं युज्यते। अयं विषयः गृहीतः वा? गृहीतः। तर्हि प्रश्नः भवति किल, किमर्थम् इदम् अधिकरणम् इति चेत् पश्यन्तु, अत्र अधिकरणान्तररचना किम् आदाय इत्युक्ते स्तुतौ तत्र किञ्चित् निमित्तं भवति किल। ये स्तुतिः इति तु अङ्गीक्रियते, परन्तु तत्र गौणीवृत्तिः अङ्गीकृता। पूर्वस्मिन् अधिकरणे निरूपणावसरे अस्माभिः प्रदर्शिता गौणीवृत्तिः कथं गृहीता इति। सिंहगत गुणसजातीय गुणवान् इत्यर्थः लभ्यते इति उक्तम्। अत्रापि तादृशी एव गौणी गृहीता, परन्तु पश्यन्तु, पूर्वस्मिन् अधिकरणे किं तत् सिद्धि इत्यत्र सिद्धिर्नाम तत्कार्यकारित्वं गृहीतम्। अधुना तु तद्गत उत्पत्ति प्रभवः तत् स्वीकृत्य तत् सजातीय प्रभवत्वम् अत्र ब्राह्मणे वर्तते। अग्नेः यादृश उत्पत्तिः वर्तते तादृशी एव उत्पत्तिः ब्राह्मणस्य इति कृत्वा तत्र वैलक्षण्यं द्रष्टव्यं वर्तते। तर्हि अत्र जातिशब्दस्य कः अर्थः इत्युक्ते उत्पत्तिः, तदादाय एव आग्नेयशब्दः ब्राह्मणस्तावकः इत्युच्यते। अयं विषयः गृहीतः वा? गृहीतः। यद्यपि ब्राह्मणे न अग्निसम्बन्धः, तथापि अग्निसम्बन्धः कः अस्ति ब्राह्मणे? मुखजन्यत्वगुणः विद्यते। तत् कथं ज्ञातम् इति चेत्, तथा च अग्निब्राह्मणयोः मुखजन्यत्वं क्वचित् अर्थवादे समाम्नायते। पुत्र प्रजापतिरकामयत प्रजा ये येति समुखतस्त्रिवृतन्निरमिमीत तमग्निर्देवतान्वसृज्यत गायत्री छन्दः रथन्तरं साम ब्राह्मणो मनुष्याणाम् अजः पशूनां
तस्मात् ते मुख्यामुखतो ह्यसृज्यन्त इति वेदवाक्यं किञ्चित् अस्ति, अर्थवादवाक्यम्। अत्र किं निरूप्यते इत्युक्ते सृष्ट्यादौ प्रजापतिः एकाकी आसीत्, सः एवम् अचिन्तयत् किमिति, अहं सृष्टिं करोमि इति। प्रजापतिः अकामयत प्रजायेयम् इति, इत्युक्ते जगदात्मना बहुर्भवेयम् इति सः अकामयत। तदनन्तरम् आदौ कस्य सृष्टिम् अकरोत् इत्युक्ते समुखतस्त्रिवृत निर्मीत, त्रिवृत् इति स्तोमः संख्या, नवसंख्या, ऋग्गतसंख्या, ताम् उत्पादितवान्। अनन्तरम् अग्निः देवेषु अग्निम् असृजत, अनन्तरं देवजातो इत्यर्थः। अनन्तरं गायत्री छन्दः, गायत्री छन्दः अपि ब्राह्मणस्य मुखात् निर्गतम् इत्यर्थः। एते सर्वेपि प्रजापतेः मुखात् निःसृताः पदार्थाः। अनन्तरं रथन्तरं साम, सामसु रथन्तरं साम ब्रह्मणः मुखात् निर्गतम् इत्यर्थः। अनन्तरं मनुष्याणां ब्राह्मणः, तर्हि पश्यन्तु, देवेषु अग्निः, मनुष्येषु ब्राह्मणः, उभयोः ब्रह्ममुखप्रभवत्वं वर्तते, तदेव अत्र उक्तम्। तस्मात् आग्नेय शब्दः स्थावकः। तत्र पश्यन्तु अन्ते तस्मात् ते, ते इत्युक्ते एते, गायत्रं छन्दः, अनन्तरं किं रथन्तरं साम, ब्राह्मणः, अग्निः, एते सर्वेपि मुख्याः। कुतः? मुखात् उत्पन्नाः इति कृत्वा मुख्याः। मुख्याः, पश्यन्तु वेदवाक्यमपि तथैव अस्ति, तस्मात् ते मुख्याः मुखतः हि असृज्यन्त। यस्मात् मुखात् एते उत्पन्नाः वर्तन्ते, तस्मात् एते मुख्याः। तस्मात् आग्नेय शब्दः स्थावकः, अग्निवत् अयं ब्राह्मणः मुख्यः इति अस्य अर्थः। तर्हि आग्नेय शब्दस्य स्थावकत्वं क्लुप्तम् इति निरूपितम्। एवमेव ऐन्द्रः, राजन्यः, वैश्यः, वैश्वदेवः इत्यादिषु द्रष्टव्यम्। एतादृशरीत्या एव तत्रापि स्थावकत्वम् ऐन्द्रशब्दस्य, वैश्वदेवशब्दस्य च द्रष्टव्यम्। आग्नेयो ब्राह्मणः अत्रापि पूर्ववत् सर्वनिर्णयः। आग्नेय शब्दः ब्राह्मणस्य स्थावकः, पूर्ववत् सर्वनिर्णयः इत्युक्ते पूर्वदेव पूर्वपक्षः, सिद्धान्तोऽपि तादृशः एव। परन्तु तत्र द्वारं भिद्यते। कथं? पूर्वं तु तत्सिद्धिः अर्थात् तत्कार्यकारित्वम् आसीत्, अधुना तु तथा नास्ति, समानप्रभवत्वम्। अत एव द्वारं तु इत्यत्र तु इत्यनेन पूर्वापेक्षया इदमेव वैलक्षण्यम् इति प्रदर्श्यते। द्वारं तु मुखजन्यत्वम् आग्नेयत्वेन संस्तवे। तत्र निमित्तं किं? मुखजन्यत्वं, एकमुखप्रभवत्वं तत्र द्वारं निमित्तं वर्तते। अनन्तरम् अथ पंचदशं सारूप्याधिकरणं। सारूप्यं नाम समानरूपत्वम् इत्यर्थः। समानरूपत्वं नास्ति, समानरूपवत्वम् इति वक्तव्यं। समानरूपवत्वम्। आदित्यो यूप इत्यत्र स्तुतिरादित्य शब्दतः द्वारं चाक्षुष सारूप्यं घृताक्ते तैजसेऽस्ति तत्। अत्र किं वाक्यं, विषयवाक्यं किम् अस्ति इत्युक्ते आदित्यो यूपः एवं यजमानो यूपः इत्यादि वाक्यानि विषयः। तत्र आदित्य शब्दस्य अर्थः कः इत्युक्ते आदित्य देवता विधीयते वा अथवा गुणः विधीयते इति वा अथवा यूपस्य नामधेयं वा इति पूर्ववदेव पृष्ट्वा नामधेयत्वं न युज्यते, अत्यन्तभेदः अस्ति। एवम् आदित्यरूपगुणः अपि अत्र न विधीयते। तर्हि
आदित्यशब्दस्य अर्थः कः इत्युक्ते आदित्यशब्दः यूपस्य स्थावकः वर्तते। कथम् आदित्यशब्देन यूपस्य स्तुतिः इति चेत् साम्यम् उभयोः समान रूपवत्वम् आदाय कथम् आदित्यस्य यूपस्य च समान रूपत्वम् इति चेत् तदुच्यते आदित्ये यत् चक्षुर्गम्यं तेजस्वित्वं तद्यूपे अस्ति। तेजस्वित्वम् इत्युक्ते प्रकाशः तद्यूपे अस्ति। आदित्ये यादृश प्रकाशः वर्तते तेजः तद् अत्रापि वर्तते। तदपि कथम् इति चेत् पश्यन्तु, घृताक्तस्य यूपस्य तेजस्वित्व अध्यवसायात्। पश्यन्तु, यूपस्य अष्टाश्रीकरणं सर्वं कृत्वा अनन्तरं किं क्रियते, यूपे आज्यं किञ्चित् लिप्यते। आज्यं तु तेजः, किञ्च तत्र उपरि चर्म यद् भवति तत् किञ्चिदिव निष्कासितं भवति किल, तदुपरि एवं लेप्यते तेजः। ततः परं किञ्चित् जाज्वल्यं भवति तत्। अवगतं वा इदं कथमिति? प्रयोगे भवद्भिः दृष्टं स्यात्। आज्यलेपनं क्रियते किल, एवं लेपनेन तस्य प्रकाशः भवति इत्यर्थः। तथा च अयमपि आदित्यसदृशः जातः, तत् सादृश्यमादाय एव अत्र निरूपणं क्रियते। पश्यन्तु, आदित्ये यत् चक्षुर्गम्यं, चक्षुषा गम्यम् इत्यर्थः। चक्षुषा एव किल तत् तेजः गृह्यते। तथा च चक्षुर्गम्यं यत् तेजस्वित्वं तद्यूपे, तत् तेजस्वित्वं यूपेऽपि अस्ति। कथं? घृताक्तस्य यूपस्य तेजस्वित्व अध्यवसायात् अवगम्यमानत्वात् इत्यर्थः। ततः तस्मात् कारणात् आदित्यशब्देन यूपः स्तूयते इति एकं वाक्यं स्वीकृत्य निरूपणं कृतम्। एतादृशानि वाक्यानि यत्र यत्र दृश्यन्ते तत्र सर्वत्र एतादृशः एव सिद्धान्तः ग्राह्यः। तत् प्रदर्शयति। एवं यजमानो यूपः इत्यत्र चक्षुर्गम्य ऊर्ध्वत्वस्य समानत्वात् यजमानशब्देन यूपः स्तूयते। यजमानो यूपः इति वर्तते। कथं यूपः यजमानः भवितुमर्हति? अत्र प्रस्तरवत् तत्कार्यकारित्वमपि न सम्भवति। यूपेन यजमान साध्य कार्यं किमपि न क्रियते। यजमानेन यत् क्रियते कर्म, तादृशं कर्म यूपेन न क्रियते। यूपस्य कार्यं किम् अस्ति? तत्र बन्धनं क्रियते कस्य पशोः। एवं उद्गात्रादीनां स्पर्शः तत्र क्रियते, तत् स्पृष्ट्वा गायन्ति। तद् यजमानेन न क्रियते। तर्हि यजमानकार्यकारित्वं यूपे नास्ति प्रस्तरवत्। यदि स्यात् यजमानकार्यकारित्वं, तर्हि किमिव अत्र सिद्धान्तः भवेत्? अत्र तत्सिद्धि इति अस्माभिः उक्तं किल। तत्सदृशेन यजमानस्य च यूपस्य च यागसाध्यत्वम् इति एकः गुणः स तु अस्ति। यागसाधनत्वं तदादाय इति, यागसाधनत्वं तदादाय उच्यते चेत् तत्सिद्धि अधिकरणे यादृशः सिद्धान्तः गृहीतः सः वक्तव्यः। तथापि वक्तुं शक्यते। परन्तु अत्र कथम् उच्यते इत्युक्ते, यजमानः दीर्घः उन्नतः अस्ति किल, सः तिष्ठन् कार्यं करोति चेत् तदानीं सः कीदृशः भवति? दीर्घः भवति। तद् दैर्घ्यमादाय अत्र उच्यते। तत्सादृश्यं यूपे। यूपः एवं निखन्यते किल तत्र। तत् किमिव भवति? अस्माभिः यदा स्थीयते तदानीम् अस्माकं शरीरं कीदृशं भवति? तादृशं भवति तत् इति आदाय उच्यते। एवं यजमानः यूपः इत्यत्र चक्षुर्गम्य ऊर्ध्वत्वस्य, ऊर्ध्वत्वं कथम् इत्युक्ते, यजमानः तिष्ठति चेत् यथा भवति तादृश ऊर्ध्वत्वं यूपेऽपि भवति इति कृत्वा समानधर्मः, समानरूपवत्वं वर्तते। चक्षुर्गम्य ऊर्ध्वत्वस्य समानत्वात्
यजमान शब्देन यूपः स्तूयते। आदित्यो यूपः इत्यत्र स्तुतिः आदित्य शब्दतः, आदित्य शब्दतः स्तुतिः अवगम्यते इत्यर्थः। तत्र द्वारं किं, सर्वत्र स्तुतिः इत्येव, द्वारं केवलं विद्यते इति पूर्वस्मिन् अधिकरणेपि उक्तम्। अत्रापि पश्यन्तु, स्तुतिः इत्येव सिद्धान्तः, परन्तु द्वारं भिद्यते, अतएव द्वारम् इत्यारभ्यते। द्वारं तु इति पूर्वमुक्तं, तद्वदेव अत्रापि द्वारं तु भिद्यते। किं तत्? चाक्षुष सारूप्यं, सारूप्यम् इत्युक्ते समानरूपवत्वं। कथं? घृताक्ते तैजसेऽस्ति तत्, घृत अक्ते तैजसे तैजस्वित्वे सारूप्यं वर्तते, तत् अस्ति, तत् इत्युक्ते सारूप्यं वर्तते इति श्लोकस्य अर्थः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननम्।